श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकम्। श्रीवेदान्तदेशिकविरचितः गरुडदण्डकस्य पञ्चमः अन्तिमश्च भागोऽयम्। इतः परं फलश्रुतिः रचयितुः नामाङ्कनमिति श्लोकद्वयेन दण्डकः अयं समाप्तिं गच्छति। पूर्वश्लोकेन अर्थात् चतुर्थश्लोकेन अध्यात्मविद्यां सम्प्रार्थ्य प्रकृतश्लोके विष्णुभक्तिं मुक्तिं च याचते कविः। आदौ श्लोकानुसन्धानम्। मनुरनुगत पक्षिवक्त्र स्फुरत्तारकस्तावकश्चित्र भानुः प्रिया शेखरस्त्रायतानस्त्रिवर्गापवर्ग प्रसूतिः परव्योमधामन्वलद्वेषि दर्पज्वलद्वालकेय प्रतिज्ञावतीर्णस्थिरां तत्त्वबुद्धिः परां भक्तिधेनो जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधीतामुधा कामहीना महीना महीनान्तक। अत्रापि पुनः अस्मिन् श्लोके द्रागिष्ठानि पदानि। प्रथमपदमेव तथा मनुरनुगत पक्षिवक्त्र स्फुरत्तारकस्तावकश्चित्रभानुप्रियाशेखरः इति प्रथमं पदम्। अत्र पञ्चाक्षरी गरुडमन्त्रः उक्तप्रायः। तत् कथमिति अवलोकयामस्तावत्। आदौ गरुडपञ्चाक्षरी इति मन्त्रः इत्थमत्र प्रदर्श्यते। मन्त्रः तथा सर्वत्र सर्वैः सार्वजनिकरूपेण न उच्चारणीयाः इति कारणेन अत्र केवलं प्रदर्शनमात्रम्। अत्र प्रणवतः आरभ्य 5 अक्षराणि सन्ति। एकैकस्य अक्षरस्य अन्वयः श्लोकस्थ एकेन भागेन सह इत्थमन्वेति। मनुशब्दस्य प्रणवपर्यायवाची अयं शब्दः। अतः अत्र पञ्चाक्षर्यां प्रथमवर्णः प्रणवः अत्र अनेन मनुशब्देन उक्तः। अनुगत पक्षिवक्त्र इति वर्तते तदग्रे। अनुगत नाम तदनुसृत्य नाम प्रणवशब्दमनुसृत्य इत्यर्थः। पक्षिवक्त्र प्रणवम् अनुगच्छति यो भागः अनुगतः पक्षिवक्त्र इति शब्दः पञ्चाक्षरी मन्त्रे क्षवर्णः तं सूचयति। पक्षिवक्त्र पक्षेः मुख अर्थात् तस्य तुण्डः क्ष इति वर्णोऽपि लेखविन्यासेन तथा पश्यामश्चेत् गरुडचञ्चु यथा भवति तदाकारे एव दृश्यते इति अत्र स्वारस्यम्। स्फुरत्तारकस्तावकः तारकशब्देन अत्र त्राता तारयति इति तारकः। पारक्षणे इति धातुमूलम्। अतः अनेन मन्त्रस्थः पा इति वर्णः उक्तः। पा इति मन्त्रस्थवर्णः, गरुडमन्त्रस्थवर्णः। मननात् त्रायते इति मन्त्रः इत्यपि उच्यते। अयमेव तारकस्तावकशब्दस्य अभिप्रायः। तारकं स्थावकः अयं स्तुतिरूपः तारयति रक्षति अनेन पा इति मन्त्रस्थवर्णः उक्तप्रायः। तदग्रे चित्रभानुप्रियाशेखरः। चित्रभानुः अग्निः, तस्य प्रिया कान्ता पत्नी स्वाहादेवी। अतः अनेन मन्त्रस्थ अन्तिमभागः स्वाहा इति शब्दः कथितः। मन्त्रस्य अयम् अन्तिमः भागः शेखर इति मूर्ध्नि तिष्ठति इति शेखरपदार्थः अर्थात् गरुडमन्त्रस्य अन्ते मूर्ध्नि तिष्ठति इति। मनुरनुगत पक्षिवक्त्रस्फुरत्तारकस्तावकश्चित्रभानुप्रियाशेखर इति पङ्क्तौ अर्थात् पदे साक्षात् गरुडपञ्चाक्षरी एव सङ्गोप्य प्रदर्शिता देशिकवर्येण। तदग्रे त्रायतां नः
नः अस्मान् त्रायतां रक्षतु। पूर्वोक्त गरुडमन्त्रः अस्मान् रक्षतु इति अभिप्रायः। त्रिवर्गापवर्गप्रसूतिः, त्रिवर्गस्य धर्मार्थकामाः त्रिवर्गाः, अपवर्गः मोक्षः। तयोः अर्थात् तेषां सर्वेषां त्रिवर्गस्य अपवर्गस्य च प्रसूतिः जन्मस्थानं त्वमेव। परव्योमधामन्, परस्य श्रीमन्नारायणस्य व्योमधामन्, वैकुण्ठमेव धाम अर्थात् वासस्थानं यस्य गरुडस्य। बलद्वेषि दर्प, बलद्वेषि पुनः अत्र बलद्वेषि दर्प ज्वलद्वालखिल्य प्रतिज्ञावतीर्ण इति एकं पदम्। तत्र बलद्वेषि दर्प, बल इति दैत्यः, तस्य दैत्यस्य द्वेषि शत्रुः इन्द्रः, तस्य इन्द्रस्य दर्पः अहङ्कारस्य ज्वलद्वालखिल्य प्रतिज्ञावतीर्ण। अत्र एका पौराणिकी गाथा श्रूयते यत् वालखिल्यमहर्षयः कदाचित् इन्द्रेण अपमानिताः, क्रुद्धास्ते तदानीन्तनस्य इन्द्रापेक्षयापि अत्यन्तं वेगवन्तं बलशालिनम् अपरमिन्द्रमेकं स्रष्टुं यागं कृतवन्त इति। तज्ज्ञात्वा कश्यपमहर्षिः एवं यागात् उत्पन्नम् इन्द्रमेव गरुडरूपेण परिवर्तितवान् इति, एवं गरुडस्य अन्यापि जननगाथा श्रूयते। अस्यैव उल्लेखः अत्र कृतः देशिकवर्येण। ज्वलद्वालखिल्यानां प्रतिज्ञातः इन्द्रस्य अहङ्कारनाशाय अन्यः इन्द्रः भवतु इति तेषां निश्चयः एव अत्र प्रतिज्ञा। तस्मात् निश्चयात् अवतीर्णः इत्यर्थः, अर्थात् तस्मात् समुद्भूतः इति। स्थिरां तत्त्वबुद्धिं, तत्त्वे सिद्धान्ते स्थिरा अर्थात् अचला दृढा बुद्धिं यो निश्चयो भवति। सिद्धान्तः इत्यस्यापि एषा एव व्युत्पत्तिः यत् सिद्धमन्तं यस्य इति। एवं तत्त्वशब्देन अत्र सिद्धान्त एव अर्थः। अतः अचला बुद्धिः तत्त्वे मम स्यात्। जगन्मूलकन्दे मुकुन्दे, जगतः मूलं सृष्टेरादिः मुकुन्दः, यद्वा मुक्तिप्रदाता मुकुन्दः, तस्मिन् परां भक्तिधेनुं, परा प्रकृष्टां भक्तिं, प्रकृष्टा भक्तिरेव धेनुः, तादृशीं धेनुं महानन्ददोग्ध्रीं, महानन्दं ब्रह्मानन्दमेव दुग्धरूपेण प्रदास्यति एषा धेनुः, तत्तादृशीं धेनुं मुधा कामहीनां, मुधा नाम व्यर्थ, कामहीना नाम कामरहिता। मुकुन्दे भक्तिः व्यर्थैः ऐहिककामैः विना तस्मात् विनिर्मुक्ता स्यात् इति अत्र अभिप्रायः। अहीनाम्, अहीनां, हीना नाम अवराः, अहीनाः नाम श्रेष्ठाः। दधीताः, दधीताः इत्युक्ते दीयताम्, अत्र प्रार्थना वर्तते। अहीनान्तक इत्युक्तौ अहीनाम् अन्तक, अहिशब्देन सर्पः अत्र ग्राह्यः। अहीनाम् अन्तक घातक, नागानाम् अन्तक इत्यर्थः। एवमाहत्य तात्पर्यमत्र। हे गरुड, तव पवित्रः मन्त्रः यश्च पञ्चाक्षरी मन्त्रः वर्तते, प्रणवतः आरभ्य पक्षिरूपबीजध्वनियुक्तः स्वाहा इति शब्देन अवसानं च गच्छति योऽयं मन्त्रः अस्मान् रक्षतु। त्वं धर्मार्थकाम मोक्षाणां चतुर्विधपुरुषार्थानामपि श्रोतः। त्वं वालखिल्य ऋषीणां तीव्रतपस्यातः इन्द्रगर्भविनाशाय इहलोके अवातरसि। अध्यात्मविद्या विधेया इति पूर्वश्लोकस्य प्रार्थना। अत्र तु एवं प्राप्तज्ञाने अधीते सिद्धान्ते वा
मम स्थिरा अचला च बुद्धिः भवतु इति अभ्यर्थयति। अग्रे विष्णुभक्तिर्नाम धेनुं च देहि इति सम्प्रार्थ्यते। या च धेनुः ऐहिक अर्थात् लोकसम्बद्ध, कामरहिता निरर्थका अर्थात् कामैरलिप्ता एवञ्च महानन्द इति क्षीरदायी च वर्तते। अन्ते उत्कृष्टसर्पाणां घातक इति सम्बोधनेन अयं श्लोकः समाप्तिं गच्छति। अत्र विशेषांशाः केचन सन्ति। अस्मिन् श्लोके बीजाक्षरसमन्वितं गरुडपञ्चाक्षरी मन्त्रं प्रथमेन पादेन शब्दान्तरैः उपस्थापिता इति तु एकम्। अन्तिमपादस्य यमकालङ्कारः अत्यन्तं सरसः। मुधा कामहीना महीनान्तक इति। अत्र हीनशब्दस्य नानार्थकः अयम् अहीनशब्दः। अतः प्रत्येकं पदं नूतनमेव अर्थं प्रतिपादयति। अग्रे फलश्रुतिः तदग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। मनुरनुगत पक्षिवत्र स्फुरत्तारकस्तावकश्चित्र भानुप्रिया शेखरस्त्रायतामस्त्रिवर्गापवर्ग प्रसूतिः परव्योमधामन्वलद्वेषि दर्पज्वलद्वालकेय प्रतिज्ञावतीर्न स्थिरां तत्त्वबुद्धिः परां भक्तिधेनो जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधिता मुधा कामहीना